श्रीवेङ्कटेशस्तोत्रं श्रीवत्सम्मनिकौसुभं च मुकुटं केवलमुद्रकितं भीभ्राणं वरदं चतुर्भुजधरं पीताम्बरोदभासितं मेघक्षामतनु प्रसन्नवदनं फुल्लारविन्देक्षणं ध्याये देवेङ्कटनायकं हरिरमादीशं सुरेर्वन्दितं वेङ्कटेशो वासुदेवः परदिनोमीतविक्रमः सङ्कर्षोऽनिरुद्ध च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दागोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनच्च नारायणादोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वो देवस्तुतहरिः श्रीनरसिंहो महासिंहः सुप्राकारः पुरात्नः प्रमाणा तु महीभर्ता मधुरः पुरुषोत्तमः चूलपुत्रप्रियशान्तो ब्रह्मादीनामरप्रदः श्रीनिधिः सर्वभूतानां भयक्रुद्धभयनाशनः श्रीरामो रामभद्रच्च भोवन्दैकमोचकः भूतावासोगिरावासः श्रीनिवासः श्रीयः पतिः अच्युतानन्दगोविन्दो विष्णुवेङ्कटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदेवाशिखामलिः इति कीर्तितं यस्य विष्णो रमीततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठे संग्रामे रिपु सङ्ग्रामे रिपुसङ्कटे सर्प पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेते रोगातोमुच्यते रोगाद् बन्धो मुच्यते बन्धनात् यद्यदिष्टतमं लोके तततः प्राप्नोत् संशयम् ऐश्वर्यराजसम्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वैश्वर्यपदं सर्वैश्वर्यपदूणाम् सर्वमङ्गलकारकं मायावीपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणतीरे रमया सह मोदते कल्याणादबुद्धगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीकृष्णार्पणमस्तु